नमो नमः। अधुना श्रीकृष्णस्तोत्रतः विंशतिश्लोकः प्रस्तूयते। क्रीडापरं भोजनमञ्जनार्थं हितैषिणी स्त्रीतनुजं यशोदा आजुहवत्प्रेम परिप्लुताक्षी गोविंद दामोदर माधवेति यदा श्रीकृष्णः गोपबालकैः सह भोजनं न कृत्वा स्नानादिकं न कृत्वा क्रीडायां निमज्जमानः सन् न आयाति तदा मातृहृदयः विगलितं भवति। सा यशोदा वारं वारं श्रीकृष्णस्य हितं कामयन्ती प्रेमपरिप्लुतहृदयेन आहूयते, हे गोविंद, हे दामोदर, हे माधव, त्वं क्रीडां परित्यज्य मित्राणि परित्यज्य अत्र सहसा आगत्य स्नानादिकं परिसमाप्य भोजनादिकं स्वीकुरु इति। सत्यमेव, यदा पुत्रः स्नानं न करोति तदा भोजनम् अपि न करोति, मातृहृदयः दुःखितं भवति। अतः यशोदा प्रेमभावेन विहुला भूत्वा व्याकुला भूत्वा पुत्रस्य आह्वानं करोति, हे कृष्ण, हे माधव, हे गोविंद, शीघ्रम् अत्र आगत्य नित्यकर्म कृत्वा भोजनादिकं स्वीकुरु। सत्यमेव, अनेन श्लोकेन मातृहृदयस्य संवेदना प्रकटिता भवति। क्रीडापरं भोजनमञ्जनार्थं हितैषिणी स्त्रीतनुजं यशोदा आजुहवत् प्रेम परिप्लुताक्षी गोविंद दामोदर माधवेति क्रीडापरं भोजनमञ्जनार्थं हितैषिणी स्त्रीतनुजं यशोदा आजुहवत् प्रेम परिप्लुताक्षी गोविंद दामोदर माधवेति। नमो नमः।